कृतं हि गौरवरक्षणकार्यं शिवेन हिन्दुस्थानस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् मानयं दक्षिणदेशो गोदाकृष्णा परिपृष्टः गगनस्पर्धितशिल्पकलान्वितगोपरभालैः विभूषितः विद्यते सुजनस्थानं सीतापरिपथपरिपरितम् अत्र शङ्कराचार्या मन्त्या केरलभागे सम्भूतः विजयनगरसाम्राज्यमिहाख्यातं हिन्दूधर्मस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् एकबालका दर्शयामि वस्तेजो हिन्दुस्थानस्य तेजो भारतवर्षस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम्। धन्यवादः। गौतमेव अत्र उपस्थिताः तच्च श्रीमद्भागवतं यत् अद्य पञ्चमो दिवसः इतः पूर्वं षष्ठो दिवसः पञ्चदिनानि व्यतीतानि पञ्चसु दिवसेषु अस्माभिः यत् श्रुतं यद् गीतं यत् उक्तं यत् अनुभूतं तत्सर्वम् अलौकिकमासीत् अद्वितीयमासीत् स्वर्गदुर्लभमासीत् बृहस्पतिसभायां वा ब्रह्मसभायां वा राजसभायां वा एवं भवति संदेहः। विश्वविद्यालयेषु नाट्यमन्दिरेषु प्रसिद्धस्थानेषु वृन्दावनद्वारकापुरी इत्यादि भगवत्क्रीडास्थलेषु एवं भवति वा संदेहः। किञ्च वयं सर्वे भाग्यशालिनः यत् अत्यन्तं विलक्षणं मधुरं सुलभं सरलं श्रीमद्भागवतं भगवतः इदं भगवतः किं भगवतः स्वरूपं भगवतः गुणाः भगवतः स्वभावः भगवतः लीलाः भगवतः नाममहिमा भगवद्भक्तानां लीलाः स्वभावः गुणाः वैशिष्ट्यं रूपं क्षेत्राणि क्रीडाः अनुभवाः एतत् सर्वं वयम् अत्र साक्षात्कृतवन्तः अनुभूतवन्तः। अहं स्वानुभवं वदामि। यदा अत्र भागवतं चलति तदा एषः गोलोको वा एतद् वृन्दावनं वा एवं भासः बहूनाम् अस्ति। एतत् सर्वं विश्वदुर्लभं किञ्च अस्मत्कृते सुलभं तत्र हेतुः गुरूणाम् अनुग्रहः।
अन्यत् किमपि न। भागवते तेषां या प्रीतिः, रतिः, गतिः, श्रद्धा, पुनः भागवतं प्रति जनस्य हृदये स्थिरं भूयात्, तदर्थं किं करवाणि, किं करवाणि, कथं कथं करवाणि इति विचिन्त्य तैः यत् प्रदर्शितं, यत् श्रावितं तत्सर्वमपि अलौकिकम्। या रात्रौ अस्माकं चर्चा आसीत्, बहवः एवं चिन्तयन्ति नाट्यशास्त्रप्रणेता भरतमुनिरेव अत्र ब्रह्मश्री दोर्बलप्रभाकरशर्मरूपेण उपस्थितो वा, अथवा कालिदासः महाकविः, साक्षात् व्यासः, साक्षात् शुकः, साक्षात् वाल्मीकिः, कवीनाम् उशना कविः इति गीतायां भगवान् वदति। उशना इत्युक्तौ शुक्रः, शुक्राचार्यः। एते सर्वेपि एकीभूय एकेन शरीरेण एकं शरीरं प्रविश्य तदपि भगवन्तम् आधारीकृत्य साक्षात् नूतन जलधर रुचिः यः श्रीकृष्णः, यस्य विषये वदन्ति वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरात् अरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखात् अरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। तादृशः श्रीकृष्णः स्वकीय गणेन सह अत्र उपस्थितः। यदा प्रथमवारं भागवत प्रवचनं, भागवत सप्ताहः सनकादिऋषयः अकुर्वन्, तस्मिन् समये पद्मपुराणे वदन्ति भागवतस्य, यतो हि भागवतमेव अस्मान् बोधयति आदिमध्यावसानेषु हरिः सर्वत्र गीयते। तस्मात् यदा यदा हरिसंकीर्तनं भवति, नामसंकीर्तनं भवति, तदा तदा संकीर्तने के उपस्थिताः भवन्ति, तर्हि तत्र प्रह्लादस्तालधारी, तरलगतितया चोद्धवः कांस्यधारी, वीणाधारी सुरर्षिः, स्वरकुशलतया रागकर्तार्जुनोऽभूत्, इन्द्रो वादीन् मृदङ्गं सरसरचनया, इन्द्रो वादीन् मृदङ्गं स्वरकुशलतया रागकर्तार्जुनोऽभूत्, यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव। एवं तदानीं कीर्तनं भवति स्म। इदानीं कीर्तनावसरे एते बालाः, वृद्धाः, ज्येष्ठाः, महिलाः सर्वेपि आगत्य आनन्दभरितहृदयाः कीर्तनं कुर्वन्ति। तत्कीर्तनं, तच्छ्रवणं, तत्स्मरणं, तद्वन्दनं, तदीक्षणम् एतत् सर्वमपि अत्यन्तं प्रियं भवति भगवतः।
अस्तु, तत्सर्वं तु अत्र चलत्येव, प्रकृतम् अनुसरामः। मया तु वक्तव्यः तालमृदङ्गं एकरूपः। सत्यं सत्यम्, अत्यन्तं मधुरम् उत्तमं मनोहरं च। अनुकरणम् अनुसरणम् अनुवर्तयितव्यं। सत्यं सत्यं सत्यं, नास्ति सन्देहः, नास्ति सन्देहः। इन्द्रो वादीन् मृदङ्गं, सः साक्षात् इन्द्रः एव। अस्यां सभायाम् इन्द्रस्थाने अस्ति सः। लक्ष्मीगणपति सेवा परिषत्, अस्मान् सर्वान् अत्र आनीतवती। तस्याः परिषदः अनेकानि उत्तमानि धर्मकार्याणि बहुवर्षेभ्यः तत्र तत्र धर्मक्षेत्रेषु भवन्ति। अस्मिन् अवसरे शरदि, कार्तिके अथवा आश्विने भगवतः विश्वनाथसन्निधौ गंगातटे मुमुक्षुभवने भगवतः पुरतः एवं यहाँ अवसरः अवकाशः वयं प्राप्तवन्तः। तत्र कारणं ब्रह्मश्री कासुल राधाकृष्ण शर्मा एवं तस्य सहकारिणः सर्वेपि लक्ष्मीगणपति सेवा परिषत् सदस्याः। तान् सर्वान् अभिनन्द्य अभिवन्द्य गुरून् प्रणम्य अद्य यज्ञः समाप्तः। अवभृतस्नानमासीत्, सुष्ठु मधुरं षड्रसोपेतं भोजनमपि प्रायः सर्वैः स्वीकृतम्। अन्नपूर्णा क्षेत्रे अपूर्णः कोऽपि न भवति, सर्वे सम्पूर्णाः भवन्ति, सर्वे अन्नेन पूर्णाः भवन्ति। अत्र अन्नेन अपूर्णः कोऽपि न भवति, अन्नेन सर्वान् पूरयति सा अन्नपूर्णा शङ्करप्राणवल्लभा। तस्याः अनुग्रहवशात् अत्र मुमुक्षुभवने वयं सर्वे सप्ताहप्रभृति प्रातःकालात् सायङ्कालपर्यन्तं यदा यदा बुभुक्षा भवति, पिपासा भवति, तदा तदा यद्यदावश्यकं तत्सर्वं प्राप्तवन्तः। तदर्थं तान् सर्वान् प्रणमामः। यज्ञ आयुष्मान् स दक्षिणाभिः। यज्ञः आयुष्मान् कथं दक्षिणाभिः? यज्ञस्य पूर्तिः दक्षिणया भवति। दक्षिणा यज्ञस्य पत्नी, जानाति वा? दक्षिणा यज्ञस्य पत्नी। सुदक्षिणा जानाति वा? सुदक्षिणा इति पदं श्रुतं वा? सुदक्षिणा कस्य पत्नी? दिलीपस्य। सुदक्षिणा इति दिलीपस्य पत्नी। तर्हि इदानीं दक्षिणासमयः। वस्तुतः श्रौते यज्ञे तस्मान् मध्यन्दिने दक्षिणा नीयन्ते। प्रातःसवनं, माध्यन्दिनसवनं, तृतीयसवनम् इति त्रिषु सवनेषु यज्ञः भवति। तत्र माध्यन्दिने सवने एव दक्षिणा दीयते। अत्र तु अवभृतानन्तरं दक्षिणा इति वयम् इदानीं किञ्च अत्र विशेषः, अत्र माध्यन्दिनं सवनमपि चलति,
यतोहि इतोपि ज्ञानयज्ञः मध्ये एव अस्ति। द्रव्ययज्ञः प्रायः समाप्तः। पञ्चयज्ञाः इति सर्वत्र वदन्ति। द्रव्ययज्ञाः, तपोयज्ञाः, योगयज्ञाः, स्वाध्याययज्ञाः, ज्ञानयज्ञाः इति। देवयज्ञः, भूतयज्ञः, पितृयज्ञः, मनुष्ययज्ञः एवं स्वाध्याययज्ञः इति। तर्हि माध्यन्दिनसवनमपि इदानीं चलति। अवभृतान्ते दक्षिणा इति स्मार्ते यद्विधानं तदपि अस्ति। तद् उभयमपि एकीकृत्य समीकृत्य इदानीं सः दक्षिणासमयः अस्तु। तत्पूर्वं यावत् सर्वं सिद्धं न भवति तावत्पर्यन्तम् अस्य अद्य पूर्णस्य ऋग्वेदसंहिता स्वाहाकारयज्ञस्य यः यजमानः ब्रह्मश्री कृष्णमूर्ति महोदयः सपत्नीकः तस्य आशयः यतोहि इदानीम् अहं तृतीये वयसि अस्मि। शनैः शनैः तृतीयं वयः अपि गच्छति, चतुर्थे वयसि प्रविशामि। तर्हि किं मम कर्तव्यं? वस्तुतः मम किं कर्तव्यम् इति विषये अत्र यद् भागवतं चलति तादृशस्य भागवतस्य नित्यं श्रवणं स्मरणं तत्पर्याप्तम्। तथापि यदा आश्रमाणां विचारः धर्मशास्त्रे भवति तदा वदन्ति अधीत्य विधिवद्वेदान् पुत्रांश्चोत्पाद्य धर्मतः इष्ट्वा च विधिवद्यागान् मनोमोक्षे निवेशयेत्। अत्र चतुर्णाम् आश्रमाणां क्रमशः प्रधानधर्मः निरूपितः। प्रथमः ब्रह्मचर्याश्रमः, उपनयनप्रभृति वेदाध्ययनसमाप्तिपर्यन्तं। तस्मिन् ब्रह्मचर्याश्रमे किं कर्तव्यं? तर्हि विधिवत् वेदान् अधीत्य वेदानां विधिपूर्वकम् अध्ययनं। प्रायः दक्षिणे देशे एतावत्पर्यन्तम् अपि वेदाध्ययनं विधिवत् एव जायमानम् अस्ति। अग्रेपि तथैव भविष्यति इति विश्वासः। किञ्च विशिष्य उत्तरभारते वेदाध्ययनम् अस्ति, विधिः नास्ति। शास्त्रस्य आदेशः विधिवत् वेदान् अधीत्य। भगवदनुग्रहेण अत्रत्याः ये द्विजाः ते सर्वे शास्त्र उपदेशं सम्यक् अवगत्य विधिपूर्वकं वेदाध्ययनं कुर्युः इति निवेदनम्। तदनन्तरं द्वितीयः आश्रमः गृहस्थाश्रमः, प्रधानः आश्रमः। गृहस्थाश्रमस्य प्राधान्यताविषये, मुख्यताविषये अथवा श्रेष्ठत्वं कीदृशम् इति विषये मनुस्मृतौ मनुः एवं वदति, यथा
सर्वप्राणिनां वायुः आवश्यकः, तथा च सर्वे वायुम् आश्रित्य यथा जीवन्ति, यः कोऽपि प्राणी शरीरी यत्र कुत्रापि गच्छति तत्र वायुः अवश्यं भवति, तद्वत् ब्रह्मचारिणः वनिनः यतिनः यत्र कुत्र वा गच्छेयुः, यथा कथं वा भवेयुः, तेषां कृते गृहस्थः वायुरिव आश्रयः भवेत्। गृहस्थः आश्रयः भवेत्, यथा वायुः सर्वेषाम् आश्रयो भवति। सः भावः प्रायः सर्वत्र दृश्यते इदानीमपि भारते। आचरणे लोपः भवति कुत्रचित्, किञ्च भावः अस्ति। अनन्तरं वनिनां जीवनविषये वदन्ति, इष्ट्वा च विधिवद् यागान्। विधिपूर्वकं यागानाम् अनुष्ठानं। यागानाम् अनुष्ठानस्य मुख्यं तात्पर्यं देवर्णापाकरणं। यथा यजुर्वेदे पठन्ति, जायमानो वै ब्राह्मणस्त्रिभिरर्णवा जायते, यज्ञेन देवेभ्यः प्रजया पितृभ्यः स्वाध्यायेन ऋषिभ्यः। तर्हि देवानां ऋणं मनुष्यस्य जन्मतः भवति। देवर्णापाकरणार्थं यज्ञानाम् अनुष्ठानं तृतीये वयसि कर्तव्यं। तच्छास्त्रवचनम् अङ्गीकृत्य स्वीकृत्य भवता देवर्णापाकरणार्थं ऋग्वेदसंहिता स्वाहाकार महायज्ञः अनुष्ठितः। सर्वे देवाः ऋक्षु स्थिताः भवन्ति। मीमांसाशास्त्रन्यायेन महर्षिः जैमिनिः देवतानां स्वरूपं, देवतानां वासः इति विषये यदा वदति तदा सः स्पष्टं वदति, मंत्रमूर्तयः देवताः। देवतानां पृथङ्मूर्तिः न भवति, अपितु मंत्राः एव देवतानां मूर्तिः। ते च मंत्राः दशसु मंडलेषु 84 अनुवाकेषु शताधिकेषु सूक्तेषु। अद्य प्रातः भवान् देवता तर्पणं कृतवान्, तदानीं तत्र काः काः देवताः हुताः पूजिताः भवन्ति इति भवान् ज्ञातवान्। सर्वाः अपि देवताः मन्त्रान् आश्रित्य एव भवन्ति, मंत्ररूपेण एव भवन्ति। अग्निर्वै देवानां मुखम्, अग्निर्वै देवानाम् अवमः, अग्निर्वै देवानां सुहृत् इत्यादि अग्नेः माहात्म्यं बहुधा प्रपञ्चितं वेदे। तादृशम् अग्निं प्रज्वाल्य, तत् अग्निप्रज्वालनमपि कथं भवति? श्रद्धया अग्निः समिध्यते,
पुनः तत्र कथं हविः हूयते? श्रद्धया हूयते हविः। ततः यद् लभ्यते तत् कथं? तदपि श्रद्धया। श्रद्धया विन्दते वसु। श्रद्धालवः जनाः श्रद्धाबलेन एव मंत्रात्मकानां देवानां सम्यक् आराधनं पूजनं तर्पणं संपाद्य अनुग्रहं प्राप्नुवन्ति। देवताभ्यः अनुग्रहः द्विविधः भवति। एकः अनुग्रहः यस्य वाञ्छा गृहस्थानां भवति। एका वाञ्छा भवति गृहस्थानां, मम इष्टं भवेत्, अनिष्टस्य परिहारो भवेत्। इष्टप्राप्तये अनिष्टपरिहारार्थं गृहस्थाः देवतानुग्रहम् इच्छन्ति। किञ्च भवादृशाः वनिनः नाम वानप्रस्थे ये सन्ति, ते ईदृशानां यज्ञानाम् अनुग्रहप्रसादफलरूपेण किं कामयेयुः? तर्हि ईश्वरप्रीतिः। यदा अन्याः सर्वाः कामनाः त्यक्ताः भवन्ति तदा एकः एव कामः अवशिष्यते जीवस्य, सः कामः ईश्वरप्रीतिः। भागवतस्य द्वितीयस्कन्धे शुकः अपि तदेव वदति परीक्षितम्। अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम्। भवान् सर्वकामो भवतु, भवान् अकामो भवतु, भवान् मोक्षकामो वा भवतु, साधनम् एकमेव, तीव्रः भक्तियोगः। सः तीव्रभक्तियोगः भगवत्प्रीतये शरीरेण मनसा वाचा इंद्रियैः बुद्ध्या आत्मना सर्वतः भवेत्। तद्वयं प्रतिनित्यं पठामः स्मरामः कायेन वाचा मनसा इंद्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् इत्यादि। तत् स्वाभाविकं जीवने भवेत्। यतो हि आचार्याः स्पष्टं बोधितवन्तः, चित्तस्य शुद्धये कर्म न तु वस्तूपलब्धये, वस्तुसिद्धिर्विचारेण न शक्यं कर्म कोटिभिः। कर्मफलं चित्तशुद्धिः। चित्तशुद्ध्यर्थं भवद्भिः अनुष्ठितं कर्म भगवते समर्पितं स्यात्। तेन सुप्रीतः परमात्मा दशसहस्राधिकमन्त्राधिष्ठाता ऋग्वेदपुरुषः सुप्रीतः सन् सपत्नीकस्य भवतः चित्तशुद्धिं कुर्यात् इत्येव वयं प्रार्थयामहे। शुद्धेन चित्तेन अवशिष्टे जीवने किं कर्तव्यम् इति प्रश्नः अवशिष्यते। भगवत्स्मरणं भगवत्स्मरणं भगवत्स्मरणम् एकः एव धर्मः भगवत्स्मरणम्। आसुप्तेः आमृतेः कालं नयेत् वेदान्तचिन्तया इति तत्र वदन्ति। भगवच्चिन्तया तत्त्वचिन्तया सः एव अस्माकं धर्मः, तदेव अस्माकं कार्यं,
तदर्थमेव अस्माकं शरीरं मनः वाक् द्रव्यं सर्वमपि समर्पितं चेत् तत् सफलं भवति। अन्यथा एतत् सर्वं तु नश्वरमेव, क्षणिकमेव। नश्वरमिति पदं भवति वा? नश्वरमिति पदं भवति वा? तदपि अत्रैव भागवते एकस्मिन् प्रसङ्गे वदन्ति शरीरं कीदृशमिति। अस्थिस्तम्भम्, एषः मण्डपः, अस्य स्तम्भाः भवन्ति। इदं शरीरम्, एषः मण्डपः इति चिन्तयतु, मन्दिरमिति चिन्तयतु। अस्य स्तम्भाः के? अस्थीनि। अस्थिस्तम्भं स्नायुबद्धम्। अत्र तु भित्तिकाः भवन्ति। अत्र किं भवति? स्नायवः भवन्ति। मांसशोणितकर्दमं, भित्तिकानिर्माणे कर्दमः उपयुज्यते। पूर्वं जलमिश्रिता मृत्तिः भवति स्म, इदानीं तच्चूर्णं भवति, सिमेण्ट् इति वदामः। तत्र सिकता भवति, तत्र जलमेलनं भवति, किञ्च सः कर्दमः एव। तेन कर्दमेन लेपः भवति। अस्य मन्दिरस्य लेपः मांसशोणितकर्दमं चर्मावनद्धं। तत्र तु वर्णलेपनं क्रियते, अनन्तरं वर्णलेपनं क्रियते। अत्र चर्मणालेपनं भवति। पुनः अस्य विशेषः कः? दुर्गन्धं। निरन्तरम् अहोरात्रम् अप्रयत्नेन बहिः किम् आगच्छति? दुर्गन्धः। अन्तः किं गच्छति? उत्तमाः पदार्थाः, मधुरं, भक्ष्यभोज्यलेह्यचोष्य इत्यादि उत्तमोत्तमाः पदार्थाः अन्तः गच्छन्ति, बहिः किम् आगच्छति? दुर्गन्धः। पात्रं मूत्रपुरीषयोः। तादृशस्य अस्य शरीरस्य यदि भगवत्सेवायां, भगवत्श्रवणे, भगवदीयसेवायां विनियोगः भवेत् तर्हि सः एव उत्तमः विनियोगः। एतावत् प्रासङ्गिकमुक्त्वा भागवते अन्ते पुनः प्रार्थ्यते, भवे भवे यथा भक्तिः पादयोस्तव जायते तथा कुरुष्व देवेश नाथस्त्वन्नो यतः प्रभो। सः भगवान् तादृशम् अनुग्रहं करोतु इति भगवती निवेदनं प्रार्थनं कृत्वा इदानीमहं राधाकृष्णशर्ममहोदयः अत्र आगच्छतु, अग्रे विप्रपूजनस्य दक्षिणाप्रदानस्य आरम्भं करोतु इति निवेदये। नमः पार्वतीपतये। हर हर महादेव। हरिनारायण दुरितनिवारण, हरिनारायण दुरितनिवारण, परमानंद सदा शिव शंकर। अन्य తీసుకొని వచ్చారా? भक्त जन प्रिय पंकज लोचन, भक्त जन प्रिय पंकज लोचन, नारायण तव दासोहम, नारायण तव दासोहम, नारायण तव दासोहम, हरि नारायण दुरित निवारण, परमानंद सदा शिव शंकर।
नारायण भगवान की जय। श्री सद्गुरुनाथ भगवान की जय। गोपाल कृष्ण भगवान की जय। आज के आनंद की काशी धाम की वंदे भारतमातरं वंदे भारतमातरं सुधाना गुरुजी सुधा श्रेष्ठ प्रतिभजवचो हे दुर्हितं विधायान्तर्वन्दे हयवदनरूपं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम् सम्मानवस्त्रेषु मध्ये प्रास्थिकपत्रं वा अथवा एतादृश अनावश्यकपत्रं वा अस्ति चेत् पूर्वमेव आपनीय ददतु नो चेत् तत् तेषां पुरतः वस्त्रं यथा दीयते अनावश्यकपत्रं तथा दीयते अतः किञ्चित् परिशीलनं करणीयम् हरि भवतां समन्वयं कृतवन्तः अतः नरेन्द्रः नराणाञ्च नरेन्द्रोऽहम् इति यथा भारतदेशस्य रक्षणार्थं नरेन्द्रः पुनः भगवदवतार एव एवमेव वेदस्य वर्धनार्थमपि अत्र ब्राह्मण मुख्यावतारं धृतवान् नरेन्द्रः इति अपि वयम् अनुभोक्तुं शक्नुमः स्वयमपि पश्यामः इदानीं प्रसन्नाचार्यः पूज्यते यजमानमपि आचार्यवस्त्रेण दक्षिणया फलैः सत्कुर्वन्ति ॐ देवापुत्रे विश्वदेवाय विष्णे यज्ञे बृहस्पति
प्रार्थये श्रीमद्भागवतस्य द्वादशसिद्धान्तकस्य 18,000 श्लोकात्मकस्य पारायणे त्रयः भगवद्भक्ताः संस्कृतज्ञाः अत्र श्रीमद्भागवतपारायणं कृतवन्तः। ते कृपया मञ्चम् आगत्य फलादिकं स्वीकुर्वन्तु इति आदौ ब्रह्मश्री श्रीमूर्तिमहोदयं प्रार्थये कृपया मञ्चम् आगच्छतु। तथैव ब्रह्मश्री श्रीगोपालकुमारशर्मवर्यं प्रार्थये कृपया मञ्चम् आगत्य फलादिकं स्वीकुर्वन्तु। महाकर्म इत्युक्ते कुमारस्वामी इत्यर्थः। कुमारस्वामी तथैव रविदेवी महोदय रविदेवी शर्मा रविदत्ताचार्य महोदय तमं प्रार्थये कृपया मञ्चम् आगत्य फलादिकं स्वीकुर्वन्तु। राममूर्ति महोदय राममूर्ति अस्ति कुमार महोदय रविदेवी महोदय कृपया आगत्य सुरासुरगणाः देवाय तस्मै नमः। वेंकटेश्वरः गुरूणां शिष्यः यः गौर्धनाथं विवृणोतु ब्रह्मश्री शतावधानी महामहोपाध्याय शास्त्री महाराजानां पूजनावसरः। अहं सर्वान् भक्तान् प्रार्थये स्वप्रतिनिधिरूपेण अत्र जायमानं पूजनं श्रद्धया अवलोकयन्तु। मनसा वयं सर्वे गुरुं पूजयामः। पूरं भास्य नलो निलोम्बरमः नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशता यस्मात् परस्मात् विभोः तस्मै श्री गुरुमूर्तये नमः।
श्री दक्षिणामूर्तये ब्रह्मानंदं परमसुखदं एवं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलाचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य तनुपेतकृत्यं वैपायनो అన్నా ఇవి చూడాలి అన్నా पुंडरीक व्यासांबरीक सुखशौनक भीष्मदास्या रुक्मांगदार्जुनविभीषणादि ब्रह्मबन्धितत्वात्मकेभ्यः ओम